अथ निदानस्थानं प्रथमोऽध्यायः। अथातो वातव्याधि निदानं व्याख्यास्यामः। यथोवाच भगवान् धन्वन्तरिं धर्मभृतां वरिष्ठम् अमृतोद्भवं चरणौ उपसंगृह्य सुश्रुतः परिपृच्छति। वायः प्रकृतिभूतस्य व्यापन्नस्य च कोपनैः स्थानं कर्म च रोगांश्च वद मे वदतां वर। तस्य तद्वचनं श्रुत्वा प्राब्रवीद्विषयां वरः। स्वयंभुरेष भगवान् वायुरित्यभिशब्दितः स्वातन्त्र्यान्नित्यभावाच्च सर्वगत्वात् तथैव च सर्वेषामेव सर्वात्मा सर्वलोकनमस्कृतः स्थित्युत्पत्तिविनाशेषु भूतानामेष कारणम् अव्यक्तो व्यक्तकर्मा च रूक्षशीतो लघुखरः तिर्यग्गो द्विगुणश्चैव रजो बहुल एव च अचिन्त्यवीर्यो दोषाणां नेता रोगसमूहराट् आशुकारिमुहुश्चारी पक्वाधानगुदालयः देहे विचरतस्तस्य लक्षणानि निबोध मे दोषधात्वग्निसमतां सम्प्राप्तिं विषयेषु च क्रियाणाम् आनुलोम्यञ्च करोत्यकुपितो निलः इन्द्रियार्थोपसम्प्राप्तिं दोषधात्वग्न्यवैकृतं क्रियाणामानुलोम्यञ्च कुर्याद्वायुरदूषितः यथाग्निपञ्चधा भिन्नो नाम स्थानक्रियामयैः भिन्नो निलस्तथा ह्येको नाम स्थानक्रियामयैः प्राणोदानौ समानश्च व्यानश्चापान एव च स्थानस्था मारुतः पञ्च यापयन्ति शरीरिणम् यो वायुर्वक्त्रसञ्चारी सप्राणो नाम देहधृक् सोऽन्नं प्रवेशयन्त्यन्तः प्राणांश्चाप्यवलम्बते प्रायशः कुरुते दुष्टो हिक्काश्वासादिकान् गदान् उदानो नाम यस्तूर्ध्वम् उपैति पवनोत्तमः तेन भाषितगीतादिविशेषोऽभिप्रवर्तते ऊर्ध्वजतृगतान् रोगान् करोति च विशेषतः आमपक्वाशयचरः समानो वह्निसङ्गतः सोऽन्नं पचति तज्जांश्च विशेषान् विविनक्तिः गुल्माग्निसादातीसारप्रभृतीं कुरुते गदान् कृत्स्नदेहचरो व्यानो रससंवहनोद्यतः स्वेदासृक्श्रावणश्चापि पञ्चधा चेष्टयत्यपि वृद्धश्च कुरुते रोगान् प्रायशः सर्वदेहगान् पक्वाधानालयोपानः काले कर्षति चाप्यधः समीरणश्च कृन्मूत्रं शुक्रगर्भार्तवानि च क्रुद्धश्च कुरुते रोगान् घोरान् वस्तिगुदाश्रयान् शुक्रदोषप्रमेहास्तु व्यानापानप्रकोपजाः युगपत्कुपिताश्चापि देहं भिञ्जुरसंशयम् अत ऊर्ध्वं प्रवक्ष्यामि नानास्थानान्तराश्रितः बहुशः कुपितो वायुर्विकारान् कुरुते हि यान् वायुरामाशये क्रुद्धश्चर्यादीन् कुरुते गदान् मोहं मूर्छां पिपासां च रुग्रहं पार्श्ववेदनां पक्वाशयस्थोऽन्त्रकूजं च शूलं नाभौ करोति च कृच्छ्रमूत्रपुरीषत्वम् आनाहं त्रिकवेदनां श्रोत्रादिष्विन्द्रियवधं कुर्यात् क्रुद्धः समीरणः वैवर्ण्यं स्फुरणं रौक्ष्यं सुप्तिं चुमुचुमायनं त्वक्स्थो निस्तोदनं कुर्यात् वग्भेदं परिपोटनं व्रणांश्च ग्रन्थीन् सशूलान् मांससंश्रितः तथा मेदश्रितः कुर्यात् ग्रन्थिन् मन्दरुजौ व्रणान् कुर्यात् शिरागतः शूलं शिरापञ्चनपूरणं स्नायुप्राप्तस्तम्भकम्पौ शूलम् आक्षेपणं तथा हन्ति सन्धिगतः सन्धीन् शूलशोकौ करोति च अस्थिशोषं प्रभेदं च कुर्यात् शूलं च तच्छ्रितः तथा मज्जगते रुक् च न कदाचित् प्रशाम्यति अप्रवृत्तिप्रवृत्तिर्वा विकृता शुक्रगे निले हस्तपादशिरोधातुं तथा सञ्चरति क्रमात् व्याप्नुयाद्वाखिलं देहं वायुः सर्वगतो नृणाम् स्तम्भनाक्षेपणस्वापशोकशूलानि सर्वगः स्थानेषूक्तेषु निसम्मिश्रः कुरुते रुजः कुर्यादवयवप्राप्तो मारुतस्त्वमितान् गदान् दाहसन्तापमूर्च्छास्युर्वायो पित्तसमन्विते शैत्यशोकगुरुत्वानि तस्मिन्नेव कफावृते
सूचिभिर्व निस्तोदस्पर्शद्वेषप्रसुप्तता शेषापित्तविकारास्युर्मारुते शोणितान्विते प्राणे पित्तावृते छर्दिर्दाहश्चैवोपजायते दौर्बल्यं सदनन्तन्द्रा वैवर्ण्यं च कफावृते उदाने पित्तसंयुक्ते मूर्छादाह भ्रमक्लमाः अस्वेदहर्षो मन्दोऽग्निश्शीतस्तम्भो कफावृते समाने पित्तसंयुक्ते स्वेददाहौष्ण्यमूर्छनं कफाधिकं च मिणमूत्रं रोमहर्षकफावृते अपाने पित्तसंयुक्ते दाहौष्णे स्यात् असृग्दरः अधक्कायगुरुत्वं च तस्मिन्नेव कफावृते व्याने पित्तावृते दाहो गात्रविक्षेपणं क्लमः गुरूणि सर्वगात्राणि स्तम्भनं चास्थिपर्वणां लिङ्गं कफावृते व्याने चेष्टास्तम्भस्तथैव च प्रायशः सुकुमाराणां मिथ्याहारविहारिणां रोगाध्वप्रमदामद्य व्यायामैश्चातिपीडनात् ऋतुसात्म्यविपर्यासा स्नेहादीनां च विभ्रमात् अव्यवाये तथा स्थूले वातरक्तं प्रकुप्यति हस्त्यश्वोष्ट्रैर्गच्छतोऽन्यैश्च वायुः कोपं यातः कारणैस्सेवितैस्त्वयि तीक्ष्णोष्णां लक्षारशाकादिभोज्यैः सन्तापाद्यैर्भूयसा सेवितैश्च क्षिप्रं रक्तं दुष्टिमायाति तच्च वायोर्मार्गं संगृणध्याशु यातः क्रुद्धोत्यर्थं मार्गरोधात् स वायुरत्युद्रिक्तं दूषयेद्रक्तमाशु तत्सम्पृक्तं वायुना दूषितेन तत्प्राबल्यादुच्यते वातरक्तं तद्वत्पित्तं दूषितेनासृजाक्तं श्लेष्मा दुष्टो दूषितेनासृजाक्तः स्पर्शोद्विग्नौ तोदभेदप्रशोषस्वापोपेतौ वातरक्तेन पादौ पित्तासृभ्याम् उग्रदाहो भवेताम् अत्यर्थोष्णौ रक्तशोफौ मृदू च कण्डूमन्तौ श्वेतशीतौ सशोफौ तीनस्तब्धौ श्लेष्मदुष्टे तु रक्ते सर्वे दुष्टे शोणिते चापि दोषाः स्वं स्वं रूपं पादयोर्दर्शयन्ति प्राग्रूपे शिथिलौ स्विन्नौ शीतलौ सविपर्ययौ वैवर्ण्यतोदसुप्तत्वगुरुत्वौषसमन्वितौ पादयोर्मूलमास्थाय कदाचिद् हस्तयोरपि आखोर्विषमिव क्रुद्धं तद्देहम् अनुसर्पति आजानुस्फुटितं यच्च प्रभिन्नं प्रसृतं च यत् उपद्रवैश्च यज्जुष्टं प्राणमांसक्षयादिभिः शोणितं तदसाध्यं स्याद्व्याप्यं संवत्सरोत्थितं यदा तु धमनिः सर्वा कुपितो भेति मारुतः तदा क्षिपत्याशु मुहुर्मुहुर्देहं मुहुश्चरः मुहुर्मुहुस्तदाक्षेपादाक्षेपक इति स्मृतः सोपतानकसंज्ञो यः पातयत्यान्तरान्तरा कफान्वितो भृशं वायुस्तास्वेव यदि तिष्ठति सदण्डवस्तम्भयति कृच्छ्रो दण्डापतानकः हनुग्रहस्तदात्यर्थं सोन्नं कृच्छ्रान्निष्वेवते धनुस्तुल्यं न मेद्यस्तु स धनुस्तम्भसंज्ञकः अङ्गुलीगुल्फजठर हृद्वक्षो गलसंश्रितः स्नायुप्रतानम् अनिलो यदा क्षिपति वेगवान् इष्टभ्याक्षस्तब्धहनुर्भग्नपार्श्वः कफं वमन् अभ्यन्तरं धनुरिव यदा नमति मानवः तदास्याभ्यान्तरायामं कुरुते मारुतो बली बाह्यस्नायुप्रतानस्थो बाह्यायामं करोति च तमसाध्यं बुधः प्राहुर्वक्षकट्यूर्भञ्जनम् कफपित्तान्वितो वायुर्वायुरेव च केवलः कुर्यादाक्षेपकं त्वन्यं चतुर्थम् अभिघातजम् गर्भपातनिमित्तश्च शोणितातिस्रवाश्च यः अभिघातनिमित्तश्च न सिद्ध्यत्यपतानकः अधोगमास्ततिर्यङ्गा धमनीरूर्ध्वदेहगाः यदा प्रकुपितोत्यर्थं मातरिश्वा प्रपद्यते तदान्यत्तरपक्षस्य सन्धिबन्धान् विमोक्षयन् हन्ति पक्षं तमाहुर्हि पक्षाघातं भिषग्वराः यस्य कृत्स्नं शरीरार्धम् अकर्मण्यम् अचेतनं ततः पतत्यसून्वापि तयत्यनिलपीडतः शुद्धवातहतं पक्षं कृच्छ्रसाध्यतमं विदुः साध्यमन्नेन संसृष्टम् असाध्यं क्षयहेतुकम् वायुरूर्ध्वं व्रजेत्स्थानात् कुपितो हृदयं शिरः शङ्खौ च पीडयत्यङ्गान्नाक्षिपन्नमये च सः निमीलिताक्षो निश्चेष्टस्तब्धाक्षो वापि कूजति
निरुच्छ्वासोऽथवा कृच्छ्वादुच्छ्वस्यान् नष्टचेतनः स्वस्थस्याधृदे मुक्ते ह्यावृते तु प्रमुह्यति कफान्वितेन वातेन ज्ञेय एषोपतन्त्रकः दिवा स्वप्नासनस्थान विवृताध्वनिरीक्षणैः मन्यास्तम्भं प्रकुरुते स एव श्लेष्मणामृतः गर्भिणी सूतिका बाल वृद्धक्षीणेष्वसृक्षे उच्चैर्व्याहरतोत्यर्थं खादतः कठिनानि वा हसतो जृम्भतो भाराद्विषमाच्छयनादपि शिरोनास्तोष्ठचिबुकललाटे क्षणसन्धिगः अर्दयित्वा निलो वक्त्रम् अर्दितं जनयत्यतः वक्रीभवति वक्त्रार्धं ग्रीवा चाप्यपवर्तते शिरश्चलति वाक्सङ्गो नेत्रादीनाञ्च वैकृतं ग्रीवाचिबुकदन्तानां तस्मिन् पार्श्वे तु वेदना यस्याग्रजोरो महर्षो वेपथुर्नेत्रमाविलं वायुरूर्ध्वं त्वचिस्वापस्तोदो मन्याहनुग्रहः तमर्दितम् इति प्राहुर्व्याधिं व्याधिविशारदाः क्षीणस्यानिमिषाक्षस्य प्रसक्तं सक्तभाषिणः न सिद्ध्यत्यर्दितं बाढं त्रिवर्षं वेपनस्य च पार्ष्णिप्रत्यङ्गुलीनां तु कण्डरायानिलार्जिता सख्नक्षेपं निगृह्णीया धृद्रसीतीः सा स्मृता तलं प्रत्यङ्गुलीनां तु कण्डरा बाहुपृष्ठतः बाहुकर्मक्षयकरी विश्वाचीतीः सा स्मृता वातशोणितजशोफो जानुमध्ये महारुजः शिरः प्रोष्टुकपूर्वं तु स्थूलप्रोष्टुकमूर्धवत् वायुं कट्यां स्थितस्तत्सत्नः कण्डरामाक्षिपेद्यदा खञ्जस्तदा भवेज्जन्तुः पङ्गुः सप्नोर्द्वयोर्वधात् प्रक्रामन् वेपते यस्तु खञ्जन्निव च गच्छति कलाय खञ्जन्तं विद्यात् मुक्तसन्धिप्रबन्धनम् न्यस्ते तु विषमे पादे रुजस्कुर्यात् समीरणः वातकण्टक इत्येष विज्ञेयः खुडकाश्रितः पादयोः कुरुते दाहं पित्तासृक्सहितो निलः विशेषतश्चङ्क्रमणात् पाददाहन्तमादिशेत् हृष्यतश्चरणौ यस्य भवतश्च प्रसुप्तवत् पादहर्षस्तविज्ञेयः कफवातप्रकोपजः अंसदेशस्थितो वायुशोषयित्वांसबन्धनम् स्थिराश्चाकुञ्च तत्रस्थो जनयत्यवबाहुकं यदा शब्दवहं स्रोतो वायुरावृत्य तिष्ठति शुद्धश्लेष्मान्वितो वापि बाधिर्यन्ते न जायते हनुशङ्खशिरोग्रीवं यस्य भिन्नन्निवानिलः कर्णयोः कुरुते शूलं कर्णशूलं तदुच्यते आवृत्य सकफो वायुर्धमनिःशब्दवाहिनीः नरान् करोत्यक्रियकान् मूकमिण्मीनगद्गदान् अधो वा वेदनां याति वर्चो मूत्राशयोत्थिता भिन्दन्तीव गुदोपस्थं सा तु नित्यभिधीयते गुदोपस्थोत्थिता सैव प्रतिलोमविसर्पिणी वेगैः पक्वाशयं याति प्रतितूनीति सा स्मृता साटोपम् अत्युग्ररुजम् आध्मातम् उदरं भृशम् आध्मानमिति जानीया घोरं वातमिरोधजम् विमुक्तपार्श्वहृदयं तदेवामाशयोत्थितम् प्रत्याध्मानं विजानीयात् कफव्याकुलितानिलम् अष्टिलावद्घनं ग्रन्थिम् ऊर्ध्वम् आयतमुन्नतम् वाताष्ठीलां विजानीयात् बहिर्मार्गावरोधिनीम् एनामेव विजानीयात् वातविमूत्ररोधिनीम् प्रत्याष्ठीलामिति वदेज्जठरे तिर्यगुत्थिताम् इति सुश्रुतसंहितायां निदानस्थाने वातव्याधिनिदानं नाम प्रथमोऽध्यायः।